हरि ओम सर्वेभ्य भागवत रसरसिकेभ्य सुमध्यानम नमांसि भूयांसि सूतस्य मनसि पुनः प्रश्न आगच्छति शंका भवति एतदर्थम सह परीक्षितस्य विषये किं पृच्छति सूतम् किमाख्याति च शृण्वन्तु नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीयधनानि शत्रवः कथं सवीरः श्रियमङ्गदुस्तजाम् यो वैशतोत्स्रष्टुमहो सहासुभिः यो वैशतोत्स्रष्टुमहो सहासुभिः शौनक उवाच हे सूत महाभाग शत्रवः आत्मनः शिवाय कल्याणाय धनानि आनीय यत् पाद निकेतम नमन्ति अर्थात यह परीक्षितो अस्ति तस्य पुरतः शत्रुः अपि शत्रवः धनम आनीय स्थापयन्ति यस्मिन् काष्ठफलक पट्टे सः परीक्षितः पादौ निक्षिपति तत् पाद निकेतम काष्ठफलक पट्टम शत्रवः नमन्ति अहो कथम सह युवा वीर है श्रियमंग दुस्त्यजाम सहसु भी असु भी सह प्राण ही सह वा उत्सृष्टुम एषत अर्थात सह परीक्षित राजा अतीव वीर है युवा आसीत तस्य पुरतः शत्रवः अपि नमन्ति स्म पुनः सह कथम ताम राज्य लक्ष्मीम स्वप्राणैः सार्धं त्यक्तुं तत्परः अहो महदाश्चर्यमेतत् कथनस्य भावोऽयं यत् राजा परीक्षितः सर्वतः समर्थ राजा आसीत् शत्रवो अपि भीताः भवन्ति स्म इति दृष्ट्वा शौनकस्य मनसि प्रश्नः उदेति यत् तथापि राजा परीक्षितः स्वराज्य लक्ष्मीं त्यक्त्वा स्वप्राणान्नपि किमर्थं त्यक्तुम् इच्छति अस्मिन् विषये सः समाधानार्थं सूतं कुलपतिं निवेदयति नमो नमः धन्यवादाः